संपूर्ण आरोग्यता धन्वंतरी देवता मार्कंडेय आयुष्याभिवृद्ध्यर्थं धनकरवस्तुवाहनपूर्णपूर्णाभिवृद्ध्यर्थं राजद्रार्कं वंशाभिवृद्ध्यर्थं गोत्राभिवृद्ध्यर्थं करुणीनाम पूर्वक व्यापार खंडांतर अखंड व्यापार यजमानस्य मच्चक्रूर्मोलाहश्च नारसिंहस्य वामनः रामोरामश्च कृष्णश्च बौद्धः कल्किरेव च दशावतारदेवता त्रैत्रिंशत्कोटिदेवता यजमानस्य मातृदेवता पितृदेवता गुरुदेवता कुलदेवता इष्टदेवता परिपूर्ण अनुग्रह प्रसाद सिद्धिरस्तु भगवद्भागवत आचार्य कृपाकटाक्ष सिद्धिरस्तु सर्वे जनाः सुखिनो भवन्तु समस्त सन्मङ्गलानि सन्तु यजमानस्य क्रोधिनाम संवत्सर वसन्तनवरात्रि उत्सव श्रीमद् रामायण सुंदराकांड पारायण यजमानस्य हनुमत् विजयोत्सव पर्वकाल समेत अन्नदान वितरण प्रसाद वितरण सकल कार्य पुष्पालंकार वितरण सर्वत्र यजमानस्य सकल फल सिद्ध्यर्थं मंजुसूक्त हवनार्घ्य पंचामृत मंजुसूक्त विधानेन अभिषेकार्चन पूजेन कुटुंबस्य समान्धवस्य सर्वभाजाङ्गञ्जनाय नमः सर्वबन्धविमोक्त्रे नमः रक्षोविध्वंसकाराय नमः परविद्यापरिहराय नमः परशौर्यविनाशने नमः परमन्त्रादिकर्त्रे नमः परमन्त्रादिकर्त्रे नमः परयन्त्रप्रभेदकाय नमः सर्वग्रहविनाशिन्ये नमः भीमसेन सहायकृते नमः सर्वदुःखहराय नमः सर्वलोकचारिणे नमः मनोजवाय नमः पारिजातत्रस्तराय नमः सर्वमन्त्रस्वरूपवदे नमः सर्वमन्त्रात्मकाय नमः कवीश्वराय नमः महाकायाय नमः प्रभवे नमः परसिद्धिकराय नमः सर्वविद्यासम्पत्प्रदायकाय नमः अभिसेनानादकाय नमः भविष्यत्प्रचुरणाय नमः कुमारब्रह्मचारिणे नमः रत्नकुण्डलदीप्तिमते नमः सञ्जलद्वारसन्नब्धलम्बमानसिकोज्ज्वलाय नमः गन्धर्वविद्यातत्त्वज्ञानाय नमः महाबलपराक्रमाय नमः ताराग्निर्मोक्त्रे नमः शृङ्गलाबन्धमोचकाय नमः सागरोत्तारकाय नमः राज्ञाय नमः रामदूताय नमः प्रतापदे नमः माननाय नमः केसरीसुताय नमः सीताशोकविनाशकाय नमः अञ्जनानन्दगर्भसम्भूताय नमः बालार्कदृशाय नमः भीषणप्रियकराय नमः वृषग्रीवकुलान्तकाय नमः लक्ष्मणप्राणदात्रे नमः वज्रकाय कमलानाभाय नमः लङ्किनीभञ्जनाय नमः श्रीमते नमः सिंहिकाप्राणभञ्जनाय नमः गन्धमादनशैलस्ताय नमः लङ्कापुरनिवादकाय नमः हरिमर्कटमर्कटाय नमः कान्ताय नमः शान्ताय नमः प्रसन्नात्मने नमः शतकण्ठमदापदे नमः श्री सीता समेत श्री रामपादसेवाय नमः वीराञ्जनेय स्वामिने नमः ఒక మూడు పెద్ద ప్రసాదాలు తీసుకుంటాం रामचंद्र भगवान की पवन सुत हनुमान की ఇంకొక మూడు ప్రదక్షిణాలు చేసుకోండి స్వామి. యాని కాని చ పాపాని జన్మ అంతరకృతాని చ పాపోహం పాపకర్మహం పాపాత్మా పాపసంభవ అన్నిధా శరణాస్మి మమేవ भक्तिहीनं जनार्दन कपीश्वर यत्पूजितं मया देव परिपूर्ण
फलं तदस्तुते श्रीमानस्य व्यापारं व्यवहारं व्यवहारं सकल मनोवाञ्छां सपरिवाराणां सपौत्रिकानां सबान्धवानां क्षेमस्थैर्यधैर्यशूरवीर्यविजय अभय आयुरारोग्यमः ऐश्वर्याभिवृद्ध्यर्थं धर्मार्थकाममोक्ष चतुर्विधफलपुरुषार्थसिद्ध्यर्थं सकलमनोवाञ्छासिद्ध्यर्थम् इष्टकाम्यार्थफलसिद्ध्यर्थं श्री सीतारामलक्ष्मण भरतशत्रुघ्नमत्समेत वीरांजनेय स्वामी देवता संपूर्ण अनुग्रहता सिद्ध्यर्थं अंदर चुकन ఒకసారి మమ క్షేమ స్థైర్య चतुर्विध फल पुरुषार्थ सिद्ध्यर्थं मम श्री वीरांजनेय स्वामिनः संपूर्ण తక్షిల మీడియా ఛానల్ని సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి.